अस्य श्री भगवदादित्यस्तोत्रमहामन्त्रस्य अगस्त्यवंशिः अनुष्टुप्-छन्दः सूर्यनारायणो देवता सोमबीजं यं शक्तिः मम कीलकं ममादित्यप्रसादसिद्ध्यर्थे जपे विनियोगः आदित्याय अङ्गुष्ठाभ्यां नमः अर्काय तर्जनीभ्यां नमः दिवाकराय मध्यमाभ्यां नमः प्रभाकराय अनामिकाभ्यां नमः सहस्रकिरणाय कनिष्ठिकाभ्यां नमः मार्ताणाय करतलकरपृष्ठाभ्यां नमः एवं हृदयादिन्यासः भूर्भुवः सुवरोमिति दिग्बन्धः ध्यानम् ध्यायेत् सूर्यमनन्तकोटिकिरणं तेजोमयम् भास्करं भक्तानामभयप्रदं दिनकरं ज्योतिर्मयं शङ्करम् आदित्यं जगदीशमच्युतमजं त्रैलोक्यचूडामणिं भक्ताभीष्टवरप्रदं दिनमणिं मार्ताण्डमाद्यं शुभम् कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः जन्म मृत्युजरा व्याधि संसार भयनाशनः ब्रह्मस्वरूप उदये मध्याह्ने तु महेश्वरः अस्तकाले स्वयं विष्णुः त्रयीमूर्तिर्दिवाकरः एकचक्ररथो यस्य दिव्यः कनकभूषितः सोऽयं भवतु नः प्रीतः पद्महस्तो दिवाकरः पद्महस्तः परं ज्योतिः परेशाय नमो नमः अण्डयोनिर्महासाक्षी आदित्याय नमो नमः कमलासनदेवेश आदित्याय नमो नमः धर्ममूर्तिर्दयामूर्ति स्तत्त्वमूर्तिर्नमो नमः सकलेशाय सूर्याय क्षान्तेशाय नमो नमः क्षयापस्मारगुल्मादिदुर्दोषव्याधिनाशनम् सर्वद्वरहरं चैव कुक्षिरोगनिवारणम् एतत्स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैन सर्वाभीष्टप्रदायकम् इति सूर्यनारायण